मङ्गलं रङ्गनाथाय मम नाथाय मङ्गलं मङ्गलं लोकनाथाय लक्ष्मीनाथाय मङ्गलम् लक्ष्मीचरणलाक्षाङ्गा साक्षी श्रीवत्सवक्षसे क्षेमङ्कराय सर्वेषां श्रीरङ्गेशाय मङ्गलम् सैकते सह्यकन्याया स्तरङ्गाणिव शीतले अतिरङ्गं भुजङ्गेन्द्रे सुखसुप्ताय मङ्गलम् रजताद्रिनिषण्णेन्द्र नीलशैलानुकारिणे शेषेशयाय श्यामाय श्रीरङ्गेशाय मङ्गलम् बाहुमेकं प्रसार्यान्यम् उपधायाति पन्नगम् निद्राणाय जदग्द्रक्ष जागरूकाय मङ्गलम् परिष्कृतासनाम्भोज परस्परतलाङ्ग्रये स्फुरत्पीताम्बरायास्तु श्रीरङ्गेशाय मङ्गलम् दर्शिताभयमुद्राय भक्तानां तद्विरोधिनां दीप्तदिव्यायुधायास्तु श्रीरङ्गेशाय मङ्गलम् सुस्मिताय सुनासाय सुदृशे सुन्दरभ्रुवे सुललाटकिरीटाय श्रीरङ्गेशाय मङ्गलम् तरङ्गितदयैर्विश्वम् अपाङ्गैरभिषिञ्चते सम्राजे सर्वलोकानां श्रीरङ्गेशाय मङ्गलम् इक्ष्वाकोर्विधिलब्धाय विभीषणकृते पुनः विश्राणिताय रामेण श्रीरङ्गेशाय मङ्गलम् ज्ञानसिद्धाञ्जनेनास्मत् देशिकैर्दर्शिताय मे नित्ये नित्यपूर्णाय श्रीरङ्गेशाय मङ्गलम् मङ्गलाशासनपरै मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् रङ्गनाथाय मङ्गलम् रङ्गनाथाय मङ्गलम् श्रीरङ्गनाथाय मङ्गलम् श्रीरङ्गनाथाय मङ्गलम्